शतं जीव शरदो वर्धमान इत्यपि निगमो भवति शतं वर्धयन्ति शतमेनमेव शतात्मानं भवति अनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः शतं जीव शरदो वर्धमान इत्यपि निगमो भवति शतमिति शतं दीर्घमायुर्मर्दयेन वर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति ऐश्वर्यं भवति शतमिति शतं दीर्घमायुः शतं जीव शरदो वर्धमान इत्यपि निगमो भवति शतमिति दीर्घमायुर्मर्दयेन वर्धयन्ति मेव शतात्मानं भवति शतमनन्दं भवति शतमैश्वर्यं भवति दीर्घमायुः शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति मनोरथाः परिपूर्णा भवन्तु यजमानस्य संकल्पितसिद्धिरस्तु यजमानस्य एकादश दिनवाराही देवता दीक्षा संपूर्णता सिद्धिरस्तु वाराही देवता प्रसादेन यजमानस्य संकल्पित समस्त कार्याणि राजद्वारे राजमुखे सर्वदा दिग्विजय सिद्धिरस्तु यजमानस्य संकल्पित समस्त कार्येषु अंतःशत्रु बहिःशत्रु निवृत्ति द्वारा मानसिक शारीरिक आरोग्य सिद्धिरस्तु भवन्तः श्रीमन्तः महान्तोऽनुगृह्णन्तु वाराही देवता प्रसादेन यजमानस्य जन्मराशिवशातु जन्मांशवशातु नामराशिवशातु नामांशवशातु ये ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यंत आनुकूल्य शुभफलावाप्तिरस्तु वाराही देवता प्रसादेन अष्टलक्ष्मी देवता स्थिरनिवास सिद्धिरस्तु अखंड ऐश्वर्याभिवृद्धिरस्तु वंशाभिवृद्धिरस्तु चिंतित मनोरथ सिद्धिरस्तु धर्मस्य जयोस्तु अधर्मस्य नाशोस्तु प्राणिषु सद्भावनास्तु विश्वस्य कल्याणमस्तु गवां संरक्षणमस्तु लोकाः समस्ताः सुखिनो भवन्तु हर नमः पार्वतीपतये हर हर महादेव हर।